महागणाधिपतये नमः। महासरस्वत्यै नमः। श्रीविष्णुरूपाय नमः शिवाय। वागर्धाविव संपृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीक्रोधिनाम संवत्सरमु दक्षिणायनमु हिमवंत ऋतौ पौष्यमासमु శుక్లపక్షము ఏకాదశి భృగువాసరము। ఈరోజు సనాతన పద్ధతిలో జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, ఈరోజు సనాతన పద్ధతిలో వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి వేదమాత యొక్క ఆశీస్సులు, అనేక శుభాభివందనములు। ఆశీర్వచనం। ఓం శతం జీవ శరదో వర్ధమాన ఇత్యభినికమో భవతి శతమితి శతం దీర్ఘమాయుర్మరుతయేనావర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః। आयुर्दा अग्ने हविषो जुषाणो घृत प्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमम्। भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यर्देऽग्निमन्नादमन्नाद्यायादधे आयङ्गौ पृष्णरक्रमेदसनन्मातरं पुनः पितरं च प्रयन्त्सुवः। त्रिगुंशद्धामविराजति वाक्पतङ्गाय शिष्ट्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्याख्यन्महिषः सुवः। यत्त्वा क्रुद्धः परोपमन्युनायदवर्त्या स्वकल्पमग्ने तत्तव पुनस्तोद्दीपयामसि यत्ते मन्यपराप्तस्य पृथिवीमनुदध्वसे। आदित्या विश्वे तद्देवा वसवश्च समाभरन् मनो ज्योतिर्जुषतामाज्यं विच्छिन्नं यज्ञगं समिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवाजिहमादयन्ताम्। सप्त ते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनिरावृणस्वाधृतेन पुनरूर्जा निवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वतः सहरय्या निवर्तस्वाग्ने बिन्वस्वधातया विश्वप्सृजा विश्वतस्पति लेकः सुलेकस्तेन आदित्या आज्यं जुषाणावियं तु केतः सकेत सुकेतस्तेन आदित्या आज्यं जुषाणावियं तु विवस्वागुम् अदितिर्देवज्योतिस्तेन आदित्या आज्यं जुषाणावियं तु। अथैतं विष्णवे चिरुं निर्वपति यज्ञो वै विष्णुः यज्ञ एवां ततः प्रतिष्ठति सोऽत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम्। श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।